श्रीमद्भागवतमहापुराण दशम स्कंद अथ एकोनसप्ततितमोऽध्याय। श्री शुक उवाच नरकं निहतं श्रुत्वा तथोद्वाहं च योषितां कृष्णेनैकेन बहुनां तद्दीदृक्षुः स्म नारदः चित्रं बतैतदेकेन वपुषा युगपत् पृथग्रहेषु व्यष्टसहस्रं स्त्रिय एक उदाभवद् इति शुको द्वारवतीं देवर्षिर्द्रष्टुमागमद् पुष्पितोपवना राम द्विजालिकुलनादितां उत्फुल्लेन्दीवरां भोजकलार कुमुदोत्पलैः छुरितेषु सरसुचैः कूजितां हंससा से प्रासादलक्षैर्नवभिर्जुष्टां प्रासादलक्षैर्नवभिर्जुष्टां स्फाटिकराजतः महामरकत प्रख्यै स्वर्णरत्नपरिच्छदे विभक्तरथ्यापथचत्वरापणैः शालासभाभिः रुचिरां सुरालयः संसिक्तमार्गाङ्गणवीथिदेहलिं पतत्पताकाध्वजवारिता तपां तस्यामन्तपुरं श्रीमदर्शितं सर्वदिष्ण्यपहे हरे सुकौशलं यत्र त्वष्टाकाष्ठेन दर्शितं तत्र षोडशभिः स्पर्शद्मसहस्रैः समलङ्कृतं विवेशैकतमं गौशौरेः पत्नीनां भवनं महद् विष्टब्धं विद्रुमस्तम्भैर्वैदुर्यफलकोत्तमैः इन्द्रनीलमयैः कुटीर्जगत्या चाहता त्विषा वितानैर्निर्मितैस्त्वष्ट्रा मुक्ता दामविलम्बिभिः दान्तैरासनपर्यङ्कैर्मण्युत्तमपरिष्कृतैः दासीभिर्निष्ककण्ठीभिः सुवासोभिरलङ्कृतं पुम्भिः सकञ्चुकोष्णीश सुवस्त्रमणिकुण्डलैः रत्नप्रदीपनिकरद्युतिभिर्निरास्तध्वान्तं विचित्रबलभिः सुशिखण्डिनोऽङ्ग नृत्यन्ति यत्र भीता गुरुधूपमक्षैर्निर्यातमिक्ष घनबुद्धय उन्नदन्तः तस्मिन् समान गुणरूपवयः सुवेश दासीसहस्रयुगतया अनुशवं गृहिण्या विप्रोदादर्श चमर व्यजनेन रुक्मदण्डेन सात्वतपतिं परिबीजयन्त्या तं सन्निरीक्ष भगवान् सहस्वथिता श्रीपर्यङ्कता सकलधर्मभृतां वरिष्ठ आनम्यपादयुगलं शिरसा किरीटजुष्टेन साञ्जलिरवि विशदासनेश्वे तस्या वनिज चरणौ तदपः स्वमूर्ना बिभ्रजगद् गुरुतरोऽपि तां पतिर्हि ब्रह्मण्यदेव इति यद्गुणनामयुक्तं तस्यैव यच्चरणशौचमशेषतीर्थं सम्पूज्य देवऋषिवर्यं ऋषिः पुराणो नारायणो नरसखो विधिनोदितेन वाण्याभिभाषमितया मृतमिष्टया तं प्राह प्रभो भगवते करवामहे किं नारदवाच नैवाद्भुतं त्वयि विभोखिल लोकनाथे मैत्रीजनेषु सकलेषु दमः खलानां निःश्रेयसा हि जगत्स्थितिरक्षणाभ्यां स्वैरावतार उरुगाय विदाम सुष्ठु दृष्टं तवाङ्घ्रियुगलं जनता वर्गं ब्रह्मादिभिर्हृदि विचिन्त्य मुगाध बुधैः संसारकोपपतितो तरणावलम्बं ध्यायं स्तराम्यनुगृहाण यथा अस्मृति स्यात् ततोऽन्यदा विशदगेहं कृष्णपत्न्यः सनारदः योगेश्वरेश्वर श्याङ्गयोगमाया विभीतिशया अद्यव्यन्तमक्षैस्तत्रापि प्रिया चोद्धवेन च पूजितः परया भक्त्या प्रत्युत्थानासनादिभिः षष्ठशा विदुषेवासौ कदा यातो भवानिति क्रियते किं पूर्णान मो पूर्णैरस्मदादिभिः। अथापि ब्रूहिणो ब्रह्मञ्जन्मै तच्छोभनं कुरु सतु विस्मित उत्थाय तूष्णीमन्य दगाद् गृहं तत्राप्यचष्ट गोविन्दं लालयन्तं सुतान् शिशुन् ततो नेस्मिन् गृहे पश्यन् मञ्जनाय तीर्थोद्य कृतोद्यमं जुहन्तं च पितानाग्निन्यजन्तं पञ्चभिर्मखैः भोजयन्तं द्विजान् क्वापि भुञ्जानमवशेषितं क्वापि सन्ध्यामुपासीनं जपन्तं ब्रह्मभाग्यतम् एकत्र चासि चरमभ्यां चरन्तमसि ब्रह्मसु अश्वैर्गजे रथैः क्वापि विचरन्तं गदाग्रजं क्वचित् शयानं पर्यङ्के स्तूयमानं च बन्दिभिः मन्त्रयन्तं च कस्मिंश्चिन्मन्त्र मन्त्रिभिः स्वदवादिभिः जलक्रीडारतं क्वापि वारमुख्या बलावृतं कुत्रचिद्विजमुखेभ्यो दधतं गाः स्वलङ्कृताः इतिहासपुराणानि शृण्वन्तं मङ्गलानि च हसन्तं हास्यकथया कदाचित् प्रियया गृहे क्वापि धर्मं सेवमानमर्थकामौ च
कुत्रचित् ध्यायन्तम् एकमासीनं पुरुषं प्रकृतेः परं शुश्रूषन्तं गुरून् क्वापि कामैर्भोगैः सपरया कुर्वन्तं विग्रहं कैश्चित् सन्धिं चान्यत्र केशवं कुत्रापि सह रामेण चिन्तयन्तं सतां शिवं पुत्राणां दुहित्रीणां च काले विद्युपया फनं दारैर्भरैस्तत्सदृशैः कल्पयन्तं विभूतिभिः प्रस्थापनोपानयनैरपत्यानां महोत्सवान् वीक्ष्य योगेश्वरे शस्य येषां लोका विशेषमिरे यजन्तं सकलान् देवान् क्वापि क्रतुभिरूर्जितहे पूर्तयन्तं क्वचित् धर्मं कूपाराममठादिभिः चरन्तं मृगयां क्वापि हयमारुह्य सैन्धवं ग्रन्थं ततः पशून् मेध्यान् परितं यदुपुङ्गवेः अव्यक्तलिङ्गं प्रकृति स्वन्तः पुरगृहादिषु क्वचित् चरन्तं योगेशं तत्तदभावबुभूत्सया अथो वाचऋषिकेशं नारदः प्रसन्निव योगमायोदयं वीक्ष्य मानुषीमीयुषो गत्यं विदाम योगमायास्ते दुर्दर्शा अपि मायिनां योगेश्वरात्मनिर्भाता भवत्पादनिषेवया। अनुजानी मां देव लोकांस्ते यशसा प्लुतान् पर्यटामी तवोद्गायन् लीलां भुवन पावरीं श्रीभगवानुवाच ब्रह्मन् धर्मसेवक्ताहं कर्ता तदनुमोदिता तस्यैक्षयन् लोकमिममास्थितः पुत्रमाखिदः श्रीशुक उवाच इत्याचरन्तं सद्धर्मान् पावनान् गृहमेधिनां तमेव सर्वगेहेषु सन्तमेकं ददर्शः कृष्णस्यानन्तवीर्यस्य योगमाया महोदयं मुहुर्दृष्ट्वा ऋषिरभूद्विस्मितो जातकौतुकः इत्यर्थ कामधर्मेषु कृष्णेन सर्दितात्मना सम्यक् सभाजितः प्रीतस्तमेवानुस्मरन्नेयो एवं मनुष्यपदवी मनुवर्तमानो नारायणोऽखिलभवाय गृहीतशक्तिः रेमेङ्ग षोडशसहस्रवराङ्गनानां सब्रीडसौहृदनिरीक्षणः सजुष्टः यानि ह विश्वविलयोद्भववृत्तिहेतुः कर्माण्यनन्यविषयाणि हरिसकार यस्त्वङ्गगायति शृणोत्यनुमोदते वा भक्तिर्भवेद् भगवती ह्यपवर्गमार्गे इति श्रीमद्भाति महाप्राणिदर्शनकन्दे उत्तराधे कृष्णगारहस्थदर्शनं नाम एकोनसप्ततितमोऽध्याय श्रीहरये नमः। ओं नमो भगवते वासुदेवाय। अथ सप्ततितमोऽध्याय श्रीशुक उवाच अथो सस्युपवृतायां कुक्कुटान् कूजतो सपन् गृहीतकण्ठ्यः पतिभिर्माधव्यो विरहातुरः वयांस्य रुरुवन् कृष्णं बोधयन्तीव वन्दिनः गायत् स्वलिस्वनिद्राणि मन्दारवनवायुवे मुहूर्तं तं तु वैधर्वी नामृश्य दतिशोभनं परिरम्भणविश्लेषात् प्रियबाहुन्तरं गता ब्राह्मे मुहूर्तौ उत्थाय वायुरु वार्युपस्पृश्य माधवः उत्थाय वार्युपस्पृश्य माधवः दध्यो प्रसन्नकरण आत्मानं तमसः परम् एकं स्वयं ज्योतिरनन्य एकं स्वयं ज्योतिरनन् न्यमव्ययं स्वसंस्थया नित्यनिरन्तक निरस्तकलमसं ब्रह्माख्यमश्वद्भवना सहेतुभिः स्वशक्तिभिर्लक्षितभावनिर्वृत्तिम् अथा पृतो भस्यमले यथा विधि क्रियाकलापं परिधाय वाससि चकार सन्ध्योपगमादिविशतमोहुतानलो ब्रह्म जजापभाग्यतः उपस्थायार्कमुद्यन्तं तर्पयित्वात्मनः कलाः देवान् ऋषिन् पितृन् वृद्धान् विप्रा नभ्यर्च्य आचात्मवान् धेनूनां रूपशृङ्गीणां साध्वीनां मौक्तिकस्रजां पयस्विनीनां गृष्टि नाम सवत्सानां सुवासां ददौ रूपे खुराग्राणां क्षौमा जिनतिलेहेशः अलङ्कृतेभ्यो विप्रेभ्यो बद्धं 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 दिने दिने गोविप्रदेवता वृद्ध वृद्ध गुरुन् भूतानि सर्वशः नमस्कृत्यात्मसम्भूतिर्मङ्गलानि समस्पृशत आत्मानं भूषयामास नरलोकविभूषणं वासोभिर्भूषणैः सुयैर्दिव्यगस्रगन् दिव्यस्रगनुलेपनैः अवेक्ष्याज्यं तथा आदर्शं गोवृषद्विजदेवतः कामांश सर्ववर्णानां पौरान्तः पुरचारिणां प्रदाप्य प्रकृतिः कामैः प्रतोष्य प्रतिनन्दत संविभज्याग्रतो विप्रान् स्रग्ताम्बूलानुलेपनैः सुहृदः प्रकृतिर्द्वारा अनुपायुक्त ततः स्वयं तावत्सूत उपानीयश्चन्दनं परमाद्भुतं सुग्रीवादेर्हयैर्युक्तं प्रणम्यावस्थितो ग्रतः गृहीत्वा पाणिना पाणिसारथेस्तमधारुहत् सात्यक्युद्धवशं युक्तः पूर्वात्रिमिव भास्करः ईक्षितवन्तः पुरस्त्रीणां सर्वब्रीडप्रेमवीक्षितः क्रीस्राद्विसृष्टो निरगाज्जातः सुहरन् मनः सुधर्माख्यां सभां सर्वैर्वृष्णिभिः परिवारितः प्राविशद्यन्निविष्टानां न सन्त्यङ्गषडोर्मयः तत्रोपविष्टः परमासन्
ने विभुर बभौ शोभाषा ककुभो बभाषयन वृतो नृसिंहैर यदुभिर् यदुत्तमो ययो डुराजो दिवि तारका गणैः तत्रोपमन्त्रिणो राजन् नाना हास्यरसैर्विभुं उपतस्थूर्णट आचार्य नर्तक्यस्ताण्डवैः पृथग् मृदङ्गवीणामुरज वेणुतालधर सुनहि नृतुर्जगुस्तुष्टुभुश्च श्रुतमाघध बन्दिनः तत्राहुर्ब्राह्मणः केचिद्दासीनः ब्रह्मवादिनः पूर्वेषां पुण्यशेषां राज्ञां च कथकयन् कथाः तत्रैकः पुरुषो राजन्नागतो पूर्वदर्शनः विज्ञापितो भगवते प्रतिहारैः प्रवेशितः स नमस्कृत कृष्णाय परेशाय कृताञ्जलिः राज्ञामावेदय दुःखं जरासन्ध निरोधजम् ये च दिग्विजये तस्य सम्मतिं न ययोर्निर्वाह प्रसह्य रुद्धास्तेनाशन्नयुते द्वे गिरि व्रजे कृष्ण कृष्ण प्रमेयात्मन् प्रपन्न भयभञ्जन वयं त्वां शरणं यामो भवभीतः पृथग् धियः लोको विकर्मनिरतः कुशले प्रमत्तः कर्मणेयं त्वदुदिते भवदर्चनेष्व यस्ता वदस्य बलवानि जीवितासां सद्यश्चि नत्य निमिषाय नमोऽस्तु तस्मै लोके भवान् जगदिनः कलयावतीर्णः संरक्षणाय खलने ग्रहणाय चान्यः कश्चित् त्वय कश्चित् त्वदीय मतियाति निदेशमीश किम्बा जनः स्वकृतं पृच्छति तन्न विद्मः स्वप्नाय तं नृपसुखं परतन्त्रमीश शश्वत भवे शश्वत भयेन स्मृतकेन दूरं वहामः हित्वा तदात्मनि सुखं त्वदनीह लभ्यम् कृष्यामहेति कृपणास्तव भामायेह तन्नो भवान् प्रणत शोकहराङ्घ्रियुग्मो बध्वान्वियुंश मगधाह्वय कर्म पाशात् यो भू भुजो युतमतङ्गज वीर्यमेको बिभ्रद्रुरोध भवने मृगराडी वाविः यो वै त्वया द्विना वकृत्व उदात्त चक्र भग्नो मृधे खलु भवन्तमनन्त वीर्यं जित्वा निर्लोक निरतं सकृदूढ दर्पो युष्मत् प्रजा रुजति नोजित तद् विधेहि दूतोवाच इति मागध समृद्धा भवदर्शन काङ्क्षिणः प्रपन्ना पादसमूलं ते दीनानां संविधीयतां शीर्षुको उवाच राजदूते ब्रुवत्येवं देवर्षिः परमद्युतिः बिभ्रत पिङ्गजटाभारं प्राहुरासीद्यथा रवि तं दृष्ट्वा भगवान् कृष्णः सर्वलोकेश्वरेश्वरः बबन्ध उथितः शीर्षा सहसभ्यः सानुगो बुधा सभा जयित्वा विधिवद् कृतासन परिग्रहं भवासे सुनितैर्वाक्यैः श्रद्धया तर्पयन् मुनिम् अपि स्विद्य लोकानां त्रयाणामकुतो भयं ननु भूयान् भगवतो लोकान् पर्यटतो गुणः न हि दे विदितं किञ्चिल्लोकेष्वीश्वरकर्तृशो अथ पृच्छामहे युष्मन् पाण्डवानां चिकीर्षितं श्रीनारद उवाच दृष्टा मया ते बहुशो दुरतया माया विभो विश्वसिजश्च मायिनः भूतेषु भूमौ शरतः स्वशक्तिभिर्बन्नेरिव छन्न रुचो न मेदभूतं तवे हितं कुर्हति साधु वेदितुं समायेदं सृजतो नियच्छतः यद्विद्यमानात्मतया अवभासते तस्मै नमस्ते स्वविलक्षणात्मने जीवशय संसरतो विमोक्षणं न जानतो नर्थबाच्छरी लीलावतारैश्वयशः प्रदीपकं प्राज्वालयत्वास्तमहं प्रपदे अथाप्याश्रावये ब्रह्म नरलोक विडम्बनं राज्ञं पैतृस्वश्रेयस्य भक्तस्य च चिकीर्षितं यक्षति त्वां मुखेन्द्रेण राजसूयेन पाण्डवः पारमेष्ट्यकामो नृपतिस्तद्भवान् अनुमोदतां तस्मिन् देव क्रतुवरे भवन्तं वै सुरादयः दिदृक्षव समेष्यन्ति राजानश्च यशस्विनः श्रवणात् कीर्तनात् ध्यानात् पूयन्ते वसायिनः तव ब्रह्ममय शेष किमुतेक्षाभिमर्शिनः यस्यामलं दिवि यशः प्रथितं रसायां भूमौ च ते भुवन मङ्गलदिग्वितानं मन्दाकिनीति दिवि भोगवतीति चाधो गङ्गेति चेह चरणाम्बु पुनाति विश्वं श्रीशुकवाच तत्र तेष्वात्मपक्षेष्व गृणत्सु विजिगीषया वाच पेशै स्मयन् भृत्य मुद्धवं प्राह केशवः श्रीभगवानुवाच त्वं हि त्वं हि न परमं चक्षुः सूर्यन्मित्रा मन्त्रार्थ तत्त्वविद तथात्र ब्रूह्यनुष्ठेयं श्रद्धमः करवा मतद इत्युपामन्त्रितो भर्त्रा सर्वज्ञेनापि मुग्धवद् निदेशं शिरसाधाय उद्धव प्रत्यभाषत इति श्रीमद्वाद महाप्राणिदशमगन्धे उत्तरार्धे भगवद्ध्याने सप्तचितमोऽध्याय श्रीहरये नमः श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव जिह्वे पिब स्वामित्वमेतदेव गोविन्द दामो
सोदर माधवेति अथ एक सप्ततितमोध्याय श्रीशुक उवाच इत्युदीरितमाकर्ण्य देवर्षे रुद्धवो ब्रवीत सभ्यानां मतमाज्ञाय कृष्ण सच महामतिः उद्धव उवाच यदुक्तं ऋषिणा देव सच साचिव्यं यक्षतस्त्वया कार्यं पैतृश्वश्रेयस्य रक्षा च शरणैषिणां यष्टव्यं राजसूयेन दिक्र दिचक्र जयिना विभो अतो जरासुत जय उभयार्थो मतो मम अस्माकं च महानर्थो हेते नैव भविष्यति यशस्य तव गोविन्द राज्ञो बद्धा विमुञ्चतः सबै दुर्विषह राजा नागायुत समो बले बलिनाम विचारणेषां भीमं सम बलं विना द्वैरथे सदुजेतव्यो मासताक्षणी सुद्युतः ब्रह्मण्यो व्यथितो बिभ्रेर् न प्रत्याख्याति करहि चेत् ब्रह्मवेशधरो गत्वा तं भीक्षेत मृगोधर हनिष्यति न सन्देहो द्वैरथे तव सन्निधौ हरि हरि निमित्तं परमेशस्य विश्वसर्ग निरोधाय हिरण्यगर्भ सर्वस्य कालस्य रूपेण स्तव गायन्ति ते विशद कर्मगृहेषु देव्यो राज्ञां स्वशत्रुपदमात्मविमोक्षणं च गोप्यश्च कुञ्जरपतिर्जनकात्मजायाः पित्रोश्चलब्ध शरण मुनयो वयं च जरासन्धवधः कृष्ण भूर्यर्थायोपकल्पते प्रायः पाकविपाकेन तव चाभिमतः क्रतुः श्रीशुको उवाच इत्युद्धव वचो राजन् सर्वतो भद्रमच्युतं देवर्षि यद्वृद्धाश्च कृष्णश्च प्रत्यपूजयन् अथा दिशद प्रयाणाय भगवान् देवकी सुता भृत्यां दारुकजयित्रादि ननुज्ञाप्य गुरुन् विभोः निर्गमयावरोधान् स्वान् स्वसुतान् सपरिच्छदान् संकर्षणमनुज्ञाप्य यदुराजं च शत्रुहन् सुतोपनीतं स्वरथमारुहद् गरुडध्वजं ततो रथद्विपभटसादिनायकैः करालया परिवृत आत्मसेनया मृदङ्गभैर्यान्नकशङ्खगोमुखै प्रघोष घोषित कुघो निराक्रमत निर्वाजिकाञ्चन शिविकाभिरच्युत सहात्मजः पतिमनुसुव्रतायोः बराम्बरा भरणविलेपन स्रजः सुसंवृता निर्विरसी चर्मपाणिभिः नरोष्ट गो महिष खरा स्वर्तरयन करेणुभि परिजन बारयसिता स्वलङ्कृता कटकुटिकं बलाम्बरा दिपस्करा ययुरधियुज्य सर्वतः बलं बृहद् ध्वजपट छत्रचामरैर्बरायुधा भरणकिरीट ब्रह्मभिः दिवांशुभिस्तु मूलरवं बभौरवेर्यथार्णवः शुभि त अतिमिङ्गिलोर्भिमिभिः अथो मुनिर्यदुपतिना सभाजितः प्रणम्यतं हृदि विदधद विहाय निशम्य तद्व्यवसितमाहृतारहणो मुकुन्दसं दर्शन निर्वृतेन्द्रियः राजदूतमुवाचेदं भगवान् प्रीडयन् गिरामाविष्ट भूदूतभद्रं वो घातयिष्यामि वामागधौ इत्युक्तः प्रस्थितो दूतो यथावदवदन् नृपान्त्येऽपि सन्दर्शनं सौरेः प्रत्यैक्षन्मुमुक्षवः आनर्तसौवीरमरुं स्थित्वा विनशनं हरिः गिरिन्नदीरतीयाय पुरग्राम व्रजाकरान् ततो दृशवतीं तीर्त्वा मुकुन्दोथ सरस्वतीं पञ्चालानथ मत्स्यांश्च शक्र प्रस्थमथागमत तमुपागतमाकर्ण्य प्रीतो दुर्दर्शनं नृणाम् अजातशत्रुर्निरगात् सोपाध्याय सुहृद्वितः गीतबादित्रघोषेण ब्रह्मघोषेण भूयसा अभ्ययाच ऋषिकेशं प्राणः प्राणमिवादृतः दृष्ट्वा विक्लिन्न हृदय कृष्णं स्नेहेन पाण्डवः चिरा दृष्टं प्रियतमं स्वस्वजेथ पुनः पुनः दोर्भ्यां परिष्वज्य रमामलालयं मुकुन्दगात्रं निर्वृतिरहता शुभः लेवे परां निर्वृतिमश्रुलोचनो नृशत्यनुस्मृत्यनुर्विस्मे विस्मृतलोक विभ्रमः तं मातुलेयं परिरभ्य निर्वृतो भीमः स्मयन् प्रेमजवा कुलेन्द्रियः यमौ किरीटी च सुरितमं मुदा प्रवृद्धवा स्वः परिरेभिरेचितम् अर्जुनेन परिशोक्तो यमा अभिवादितः ब्राह्मणेभ्यो नमस्कृत्य वृद्धेभ्यश्च यथार्हतः मानितो मानयामास कुरुशृञ्जय कैकयान् सुतमागध गन्धर्वा वन्दिनश्चोपमन्त्रिणः मृदङ्गशङ्खपटः वीणापणभगोमुखे ब्राह्मणाश्चार्बिन्दाक्षं तुष्टुभुर्नरितुर्जगोः एवं सुहृद्भिः पर्यस्तः पुण्यश्लोकशिखामणि संस्तूय यमानो भगवान् विवेशालङ्कृतं पुरं संसिक्तव्रत्मकरिणां मगधं संसिक्तव्रत्मकरिणां मदगन्धतो यैश्चित्रध्वजैः
कनकतोरणपूर्ण कुम्भे मृष्टात्मभिर्नवदुकूल विभूषण स्रगन्धैर्निर्वृत्ति निर्भिर्युवतिभिश्च विराजमान उद्दीप्त दीपबलिभिः प्रतिशदम जाल निर्यात धूप रुचिरं बिलसत्पताकं मूर्धन्य हेमकलशैरदतोरुशृङ्गैर्जुष्टं ददर्श भवन हि कुरु राजधाम प्राप्तं निशम्य नरलोचन पान पात्र मोत्सुक्य विश्लथित केश दुकूल बन्धः सद्यो विसृज गृहकर्मपथिं तल्पे द्रष्टुं ययुर्युवतयः स्म नरेन्द्र मार्गे तस्मिन् सुसंकुल इभास्वरथद विपदभिः कृष्णं सभार्यमुपलभ्य गृहाधिरूढः नार्यो विकीर्य कुसुमैर्मनसोपगुह्य सुस्वागतं विदधुरुत् स्मय वीक्षितेन ऊचो स्त्रिय पथि निरीक्ष्य मुकुन्द पत्नी स्तारा यथोरुपसः किम कार्यमुभिः यचक्षुषां पुरुषमौलिरुदारः स लीलावलोक कलयोत्सवमातनोति तत्र तत्रोपसङ्गम्य पौरा मङ्गलपाणयः चक्रुः सपर्यां कृष्णाय श्रेणीमुख्या श्रेणीमुख्या हतेन सह अन्तःपुरजनैः प्रीत्या मुकुन्दः फुललोचने ससम्भ्रमैरव्युपेतः प्राविशद् राजमन्दिरं प्रीता विलोक्य भ्रात्रेयं कृष्णं त्रिभुवनेश्वरं प्रीतात्मोत्थाय पर्यङ्कात् सश्नुषा परिसरस्वजे गोविन्दं गृहमानीय देवदेवे समादृतः पूजायां नाविदत् कृत्यं प्रमोदोपहतो नृपः पितृश्वशुरगुरुस्त्रीणां कृष्णश्चक्रेऽभिवादनं स्वयं च कृष्णया राजन् भगिन्या चाभिवन्दितः श्वश्रा संचोदिता कृष्णा कृष्णपत्नीश्च सर्वशः अनर्च रुक्मिणीं सत्यां भद्रां जाम्बुवतीं तथा कालिन्दीं मित्रबिन्दां च सैव्यां नागनजितिं सतीं अन्यस्ताभ्यागता यास्तु वास स्रं मण्डनादिभिः सुखं निवासयामास धर्मराजो जनार्दनं ससैन्यं सानुगामात्यं स्वभार्यं च नवं नवं तर्पयित्वा खाण्डवेन वह्निं फाल्गुन संयुतः मोचयित्वा मयं येन राज्ञे दिव्या सभा कृता उवास कतिजन्मासं राज्ञ प्रिय चिकित्सया विरहन रथमारूह्य फाल्गुनेन भटैर्वृतः इति श्रीमद्वादि महाप्राय दशमकन्दे उत्तरार्धे कृष्णसेन्द्र प्रसन्न गमन नाम एकसप्ततितमोऽध्याय श्रीहरये नमः श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव जिहे पिबस्वामितमेतदेव गोविन्द दामोदर माधवेति गोविन्द गोविन्द हरे मुरारे गोविन्द गोविन्द मुकुन्द कृष्ण गोविन्द गोविन्द रथाङ्गपाणे गोविन्द दामोदर माधवेति अथ द्विसप्ततितमोऽध्यायः श्रीशुक उवाच एकदा तु सभा मध्य आस्थितो मुनिभिर्वृतः ब्राह्मणैः क्षत्रियैर्वैश्यैर्भ्रातृभिश्च युधिष्ठिरः आचार्यैः कुलवृद्धैश्च ज्ञातिसम्बन्धिबान्धवैः श्रुणतामेव च इत्येषामाभाष्येदमुवाचः युधिष्ठिर उवाच ऋतु क्रतुराजेन गोविन्द राजसूयेन पावनेः यक्षे विभूतिर्भवतस्तत्सम्पादनय प्रभो त्वत्पादुके अविरतं परिये चरन्ति ध्यायन्ते भद्रनशने शुचयो गृह्णन्ति विन्दन्ति ते कमलनाभवापवर्गमासामति तदेव भगवतश्चरणारविन्द सेवानुभावमिह पश्यतु लोक एष ये त्वां भजन्ति न भजन्त्युत भो भयेषां निष्ठां प्रदर्शय विभो कुरुसृञ्जयानां न ब्रह्मण स्वपरभेदमतिस्तव स्यात् सर्वात्मन समदृश्य स्वसुखानुभूतेः संसेवतां सुरतरो रिवते प्रसादः सेवानुरूपमुदयो नविपर्ययोऽत्र श्रीभगवान् वाच सम्यग् विवसितं राजन् भवता शत्रुकर्षन कल्याणी येन ते कीर्तिर्लोकानुभविष्यते ऋषीणां पितृदेवानां सुहृदामपि न प्रभो सर्वेषामपि भूतानामीप्सितः कर्तुराडयं विजित्य नृपतिन् सर्वान् कृत्वा च जगतिं वशे संवृत्य सर्वसंभारा नाहरस्व नाहरस्व महाक्रतौ एते भ्रातृ राजन् लोकपालां ससंभवा जितोऽस्म्यात्मवतातेऽहं दुर्जयो ये यो कृतात्मभिः न कश्चिन् मत्परं लोके तेजसा यशसा श्रिया विभूतिभिर्भाभिर्भवे देवोऽपि किमु पार्थिवः श्रीशुक उवाच निश्चयं भगवद्गीतं प्रीतः फुल्लमुखाम्बुजः भ्रातृदिग्विजये युङ्क्त विष्णुतेजोपबृंहितान् सह देवं दक्षिणस्यामादिशत् सह सृञ्जयेः दिशि प्रतीच्यां नकुलमुदीच्यां सव्यसाचिनम् प्राच्यां भृगोदरं मत्स्यै कैकेयैः सह मद्रगहे ते विजित्य नृपान् वीरा आजहृ दिग्भ्यते ओजसा अजातशत्रवे भूरि द्रविडं नृपयक्ष्यते श्रुत्वा जितं जरासन्दं नृपतेर्ध्यायतो हरिः आहोपायं तमेवाद्य उद्धवो यमुवाचः भीमसेनोऽर्जुनः कृष्णो ब्रह्मलिङ्गधराश्रयः जगुर्गिरिव्रतं तात बृहद्रथसुतो यतः
ते गत्वा तिथिवेलायं गृहेषु गृहमेधिनं ब्रह्मणिं समयाचेरन् राजन्या ब्रह्मलिङ्गिनः राजन् विद्य तिथिन् प्राप्ता अनर्थिनो दूरमागतान् तन्नः प्रयच्छ भद्रं ते यद्वयं कामयामहे किं दुर्मर्षं तितिक्षूणां किं कार्यमसाधुवे किं न देयं बलान्यानां क्वपरः समदर्शिनां योनि तेन हरि शरीरेण सतां गेयं यशो ध्रुवं नाचिनोति स्वयं कल्पः स वाच्यः स्वचेव सः हरिश्चन्द्रोरन्ति देव ऊञ्च वृत्तिः शिविर्बले व्याधः कपोतो बहवो ह्यध्रुवेण ध्रुवं गतः श्रीशुकोवाच स्वरैराकृतिभिस्तां स्तु प्रकोष्ठैर्ज्ञातैरपि राजन्यबन्धून् विज्ञाय दृष्टपूर्वा न चिन्तयत् राजन्यबन्धवो हेते ब्रह्मलिङ्गानि बिभ्रति ददामि भीक्षितं तेभ्य आत्मानमपि दुस्थितं बलेर्नु श्रूयते कीर्तिर्वितदा दिक्षुकल्मषा ऐश्वर्याद् भ्रंसितस्यापि विप्रव्याजेन विष्णुना आश्रियं जिहिर्सतेन्द्रस्य विष्णवे द्विजरूपिणे जानन्नपि महिं प्रादाद्वार्यमाणोऽपि दैतराड् जीवता ब्राह्मणार्थाय कोन्वर्थ क्षत्रबन्धुना देहेन पतमानेन निहता विपुलं यशः इत्युदारमतिः प्राह कृष्णार्जुन भृगोदरान् हे विप्रा प्रियतां कामो ददाम्यात्मशिरोऽपि वः श्रीभगवान् वाच युद्धं नो देहि राजेन्द्र द्वन्द्वशो यदि मन्यसे युद्धार्थिनो वयं प्राप्ता राजन्यान्नान्नकाङ्क्षिणः असो भृगोदरः पार्थस्तस्य भ्राता अर्जुनो यम् अनयोर्मातुलेयं मां कृष्णं जानीहि ते रिपुम् एवमावेदितो राजा सः स्वच हि स्म गमागदः आह चामर्षितो मन्दा युद्धं तर्हि ददामि वः न त्वया भीरुणा योत्से युद्धि विक्लवचेतसा मथुरां स्वपुरीं त्यक्त्वा समुद्रं शरणं गतः अयं तु हि वयसातुल्यो नातिसत्त्वो न मे समः अर्जुनो न भवेद् योद्धा भीमस्तुल्यबलो मम इत्युक्ता भीमसेनाय प्रादाय महतीं गदां द्वितीयां स्वयमादाय निर्जगाम पुराद् बहिः तत समेखले वीरौ संयुक्ता वितरेतरौ जघ्न दुर्ब्रज भद्रकल्पाभ्यां गदाभ्यां रण दुर्मदौ मण्डलानि विचित्राणि सभ्यं दक्षिणमेव च चरतो शुशुभे युद्धं नटयोरिवरङ्गिणः ततश्चटचटा शब्दो वज्रनिष्पेश वज्रनिष्पेश सन्निवः गदयोः क्षिप्तयो राजन् दन्तयोरिव दन्तिनः ते वै गदे भुजवजवेन निपात्यमाने अन्योन्यतोंश कटिपादकरोरुजत्रून् चूर्णी बभू ूपेत्य यथार्कशाखे संयुध्यतोर्द्विहृदयोरिव दीप्तमन्योः इत्थं तयोः प्रहतयोर्गदयोर्निर्वीरौ क्रुधौ समुष्टिभिरयः स्पर्शैरपीष्टां शब्दस्तयो प्रहरतोरिवयोरिवासि निर्घात वज्रपरुषास्तलताडनुथ तयोरेवं प्रहरतोः समशिक्षा बलौजसः निर्विशेषमभूद्युद्धमक्षिण जवयोर्निर्व एवं तयोर्महाराज युध्यतो सप्तविंशतिः दिनानि निर्गंस्तत्र सुहृद्वन् निषिद्तिष्ठतः एकदा मातुलेयं वै प्राहराज मृगोदरा न शक्तोऽहं जरासन्धं निर्जेतुं युधि माधव शत्रो जन्ममृति विद्वान् जीवितं च जराकृतं पार्थमाप्यायन् स्वेन तेजसा चिन्तय धरे संचिन्त्यारिव धोपायं भीमस्या मोघदर्शनः दर्शयामास विटपं पाठयन्निव प्रसंज्ञया तद्विज्ञाय महासत्त्व भीमः प्रहरताम्बरः गृहीत्वा पादयोः शत्रुं पातयामास भूतले एकं पादं पदाक्रम्य दोर्भ्यामन्यं प्रगृह्य स गुदतः पाठयामास शाखामिव महागजः एक पादो रुभृषण कटिपृष्ठ स्तनां सके एक बाहोक्षी भ्रूकर्णे सकले ददृशुः प्रजा हाहाकारो महानाशि निहते मगधेश्वरे पूजयामास तुर्भीमं परिरभ्य जयाचितौ सह देवं तत्तनयं भगवान् भूतभावनः अव्यसिञ्चदमे यात्मा मगधानां पतिं प्रभो मोचयामास राजन्यान् समृद्धा मगधेन ये इति श्रीमद्भागवते महाप्राणे दशमस्कन्धे उत्तरादि जरासन्धवदनाम द्विशतितमोऽध्याय श्रीहरये नमः श्रीकृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव जिहे पिबसामृतमेत देव गोविंद दामोदर महाधवेति गोविंद गोविंद हरे मुरारे गोविंद गोविंद मुकुंद कृष्ण गोविंद गोविंद रथांगणे गोविंद दामोदर महाधवेति बोलिए श्री वृंदावन बिहारी लाल की जय श्रीधर महा श्रीधर स्वामी जी महाराज की जय श्रीमद्भागवत महापुराण की जय सत्य सनातन धर्म की जय राष्ट्रदेव पशुपतिनाथ की जय गुहेश्वरी माता की जय सत्य सनातन धर्म की जय कोटेश्वर महादेव की जय कुशेश्वर महादेव की जय बागभैरव महादेव की जय रैना देवी माता की जय महाकाली महालक्ष्मी माँ सरस्वती की जय ब्रह्मष्टा देवता की जय संपूर्ण पितृहरू की जय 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 श्री राधे श्याम।